इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका निधि झा। आदौ मुख्याः वार्ताः। गतदिने लोकसभासदनस्य सुरक्षाभङ्गम् अधिकृत्य अद्य विपक्षसदस्यानां घटनायाः विषये सातत्येन घोषपूर्वकं विरोधत्वात् आदिनं लोकसभासदनं राज्यसभासदनं च स्थगितम्। केन्द्रीयगृहमन्त्रालयेन ह्यस्तनीयायाः संसद्भवनसुरक्षासम्बन्धितघटनायाः परिप्रेक्ष्ये निरीक्षणादेशो प्रदत्तः। कृत्रिमबुद्धिमत्ता AI इति विषये वैश्विकसन्धिः इति नामकेन शिखरसम्मेलनेन ह्यः दिल्ल्यां नवदिल्ली घोषणा इत्यस्य कार्यान्वयनम् अङ्गीकृतम्। सिक्किमराज्ये विकृतऋतुत्वात् भूरिशः हिमपातेन च निरुद्धाः ये 800 पर्यटकाः उन्नतस्थलेषु अवरुद्धाः आसन् ते सेनायाः त्रिशक्तिप्रभागस्य सैनिकैः आकस्मिककार्याचरणपुरस्सरं रक्षिताः। अमेरिकायाः फेडरल् इत्यस्य सङ्केतानन्तरं भारतस्य प्रतिभागविपण्यौ उन्नततमस्तरं स्पृष्टवत्यौ। अपि च क्रीडावार्तासु पुरुषक्रिकेटस्य तृतीये अन्तिमे च अन्ताराष्ट्रिय 20 क्रिकेट् स्पर्धायाम् आतिथ्यं कुर्वता दक्षिण अफ्रीकादेशेन सह जोहान्सेबर्गे वर्गे भारतीयदलं संघर्षं करिष्यति। अथ वार्ताः विस्तरेण। गतदिने लोकसभासदनस्य सुरक्षाभङ्गम् उद्दिश्य कृतविरोधाचरणेन अद्य आदिनं लोकसभासदनं राज्यसभासदनं च स्थगितम्। लोकसभायां यदा द्वितीयस्थगनस्य अनन्तरं सायं 3 वादने सदनस्य समागमः अजायत तदा विपक्षसदस्याः घटनायाः विषये सातत्येन घोषपूर्वकम् अशिष्टाचरणम् आचरितवन्तः। ते अस्यां दिशि गृहमन्त्रिणा अमितशाहस्य वक्तव्यं सहैव सुष्ठुकार्यस्य आग्रहं कुर्वन्तः आसन्। संसदीयकार्यमन्त्रिणा प्रह्लादजोशिना नवविपक्षसदस्यानाम् अशिष्टव्यवहारस्य कारणेन अवशिष्ट शीतकालीनसत्राय निलम्बनस्य प्रस्तावः प्रस्तावितः। यथा कोलाहलः प्रचलितः तथा आदिनं सदनं स्थगितम्। पूर्वं यदा सदनस्य प्रथमस्थगनं कृत्वा अपराह्णे 2 वादनतः पुनः आरब्धं तदा काङ्ग्रेसस्य TMC, DMK, JDU इत्यादीनां सदस्याः पुनः सुरक्षाभङ्गविषये प्रशासनं विरुध्य घोषम् उत्थापितवन्तः। संसदीयकार्यमन्त्रिणा प्रह्लादजोशिना प्रोक्तं यत् गतदिनस्य घटना दुर्भाग्यपूर्णा अस्ति। संसदोः सुरक्षासम्बद्धा गम्भीरा घटना अस्ति। सः अवोचत् यत् संसदः सुरक्षां सुदृढां कर्तुं सभापतिः ओम बिड़ला अचिरमेव दलनेतृभिः सह सभाम् अकरोत्। सः इदमपि उक्तवान् यत् संसद्भिः दत्ताः केचन परामर्शाः पूर्वमेव कार्यान्विताः सन्ति। अग्रे अपि उपायाः क्रियन्ते इति ओम बिड़ला महोदयेन गृहसचिवाय उच्चस्तरीय अन्वेषणार्थं पूर्वमेव पत्रं लिखितमस्ति। एतादृशे गम्भीरे राष्ट्रियविषये राजनीतिः न कर्तव्या इति जोशी महोदयः अब्रवीत्। सभापतिः अवोचत् यत् संसदः सुरक्षायाः विषये सर्वे चिन्तिताः सन्ति। संसदः सुरक्षा लोकसभा सचिवालयस्य दायित्वं वर्तते। सुरक्षासम्बद्धविषयेषु प्रशासनं हस्तक्षेपं न करोति। रक्षामन्त्री राजनाथसिंहः अवदत् यत् अस्मिन् विषये अन्वेषणस्य आदेशः प्रदत्तः तथा च एतादृशेषु संवेदनशीलविषयेषु सर्वैः अवधानतापूर्वकं भाव्यम्। केन्द्रीयगृहमन्त्रालयेन ह्यस्तनीयायाः संसद्भवनसुरक्षासम्बन्धितघटनायाः परिप्रेक्ष्ये निरीक्षणादेशो प्रदत्तः। प्रकरणे अस्मिन् लोकसभासचिवालय पक्षतः अभ्यर्थना आसीत् यत् अस्य प्रकरणस्य आत्यन्तिकं निरीक्षणं भवेदिति। मन्त्रालयस्य प्रवक्ता
प्रवक्त्रा प्रोक्तं यत् निरीक्षणसमितेः घटनं केन्द्रीय आरक्षित आरक्षिबलम् इत्युक्ते CRPF इत्यस्य महानिदेशकस्य दयालसिंहस्य नेतृत्वे क्रियते। समितिः प्रत्यवेदने सुरक्षासंशोधनानि अपि प्रख्यापयिष्यन्ति। कृत्रिमबुद्धिमत्ता AI इति विषये वैश्विकसन्धिः इति नामकेन शिखरसम्मेलनेन ह्यः दिल्ल्यां नवदिल्ली घोषणा इत्यस्य कार्यान्वयनम् अङ्गीकृतम्। शिखरसम्मेलने उपस्थिताः सर्वे 39 सदस्यदेशाः सर्वसम्मत्या एतां घोषणां स्वीकृतवन्तः। केन्द्रीयसूचना प्रौद्योगिकी राज्यमन्त्री राजीव चन्द्रशेखरः अब्रवीत् यत् घोषणापत्रे स्वास्थ्यसेवा, कृषिः इत्यादिषु क्षेत्रेषु कृत्रिमबुद्ध्या आधारितम् अनुप्रयोगं निर्मातुं सहभागितादेशेषु नवीनतायाः सहकार्यस्य च आवश्यकतायाः उपरि बलम् अयच्छन्। नवदिल्ली घोषणायाः अन्तर्गतं सम्मेलनं विकासशीलदेशेषु केन्द्रितं भविता। सहैव विश्वस्य सर्वेभ्यः जनेभ्यः विविध कृत्रिमबुद्धिमत्तायाः मञ्चाः समाधानस्य लाभः च प्रदास्यते। अवसरेऽस्मिन् श्रीचन्द्रशेखरः अवोचत् यत् भारतेन सुरक्षितं विश्वसनीयं च AI इत्यस्य कृते सामान्यं न्यूनतमरूपरेखां सिद्धान्तान् च अन्तिमरूपेण निर्धारयितुं GPAI शासनशिखरसम्मेलनस्य आतिथ्यम् अपि प्रस्तावितम् अस्ति। सम्मेलनमिदं डिसेम्बर् मासस्य 12 दिनाङ्के आरब्धम्, अपि च अद्य समाप्तिं याति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन AIR चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। सिक्किम राज्ये विकृत ऋतुत्वात् भूरिशः हिमपातेन च निरुद्धाः 800 पर्यटकाः सेनाभिः सभृताः वृद्धैः महिलाभिः बालैश्च सह ह्यः ये पर्यटकाः उन्नतस्थलेषु अवरुद्धाः आसन् ते सेनायाः त्रिशक्तिप्रभागस्य सैनिकैः आकस्मिककार्याचरणपुरस्सरं रक्षिताः। आपदोद्धार अभियानं सम्प्रत्यपि प्रचलन् अस्ति। अमेरिकायाः फेडरल रिजर्व इत्यनेन स्वकीये प्रतिदेयमूल्येषु अपरिवर्तनीयायाः स्थितौ अथ च आगामी वर्षस्य मूल्यत्रयाणां प्रतिदेयस्य न्यूनतायाः सम्भावनाम् अभिलक्ष्य वैश्विकविपण्यां द्रुततां च परिलक्ष्य बेंचमार्क सूचनाङ्कः निफ्टी सेंसेक्स इत्यनयोः च नूतनाम् उन्नतिं स्पृष्टवन्तौ, येन प्रभाविते भारतीय आभासीय विपण्यौ अपि उन्नतिं लब्धवत्यौ। भारतदेशेन COP28 इत्याख्ये वैश्विकस्तरीये जलवायुसम्मेलने विश्वनेतारः अभ्यर्थिताः यत् ते साममत्या सह जलवायुन्याय इत्यस्य सिद्धान्तेषु ध्यानकेन्द्रितं कुर्वन्तः ग्लोबल स्टॉकटेज इति प्रक्रियायाः माध्यमेन पेरिस् सन्धेः अक्षरशः अनुकरणं भवेदिति। प्रधानमन्त्रिणा नरेन्द्रमोदिना डोनाल्ड टस्क इत्यमुं पोलैंड देशस्य प्रधानमन्त्रित्वेन नियुक्त्यर्थं वर्धापनानि सम्प्रेषितानि। पुरुषक्रिकेटस्य तृतीये अन्तिमे च अन्ताराष्ट्रिय 20-20 क्रिकेट स्पर्धायाम् आतिथ्यं कुर्वता दक्षिण अफ्रीका देशेन सह जोहानेस्बर्गे भारतीयदलं संघर्षं करिष्यति। भारतीयदलस्य नेतृत्वं सूर्यकुमार यादवः करोति। दक्षिण अफ्रीकायाश्च दलस्य नेतृत्वं एडेन मार्क्स करोति इति वार्ताः।